अहम् बांसुरी स्वराजः यः लोकसभाया सदस्यत्वेन निर्वाचितः ईश्वरस्य नामना शपे यद् अहम् विधिना स्थापितं भारतस्य संविधानं प्रति सत्यां श्रद्धां निष्ठां च धारयिष्ये अहम् भारतस्य प्रभुतां अखण्डतां च अक्षुण रक्षिष्यामि तथा यत् पदं ग्रहितुम् अहम् उद्यतः अस्मि तस्य कर्तव्याणि श्रद्धापूर्वकं निरीक्षिष्यामि अहम् बांसुरी स्वराजः यः लोकसभाया सदस्यत्वेन निर्वाचितः ईश्वरस्य नामना शपे यद् अहम् विधिना स्थापितं भारतस्य संविधानं प्रति सत्यां श्रद्धां निष्ठां च धारयिष्ये अहम् भारतस्य प्रभुतां अखण्डतां च अक्षुण रक्षिष्यामि तथा यत् पदं ग्रहितुम् अहम् उद्यतः अस्मि तस्य कर्तव्याणि श्रद्धापूर्वकं निरीक्षिष्यामि